मित्राणि, नमस्कारः। दशमकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् 11 पाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति कालोऽहम् इति। प्रथमं वयं पाठशीर्षकस्य अर्थं पश्यामः। कालोऽहम् इत्यत्र कालः अहम् इति विच्छेदः अस्ति। अधुना पदपरिचयं शब्दार्थान् च पश्यामः। कालः इत्यत्र काल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् समयः। अहम् इत्यत्र अस्मद् इति दकारान्तपुल्लिङ्गसर्वनामशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। एतत् कालस्य सार्वनामिकं विशेषणं वर्तते। अधुना अवबोधनशैलीमाध्यमेन पाठशीर्षकस्य भावम् अवगच्छामः। अस्ति अर्थात् वर्तते। अत्र वाक्ये अहम् इति सर्वनामपदं कस्मै प्रयुक्तम् अस्ति? अत्र वाक्ये अहम् इति सर्वनामपदं कालाय प्रयुक्तम् अस्ति। कः अस्ति? कालः अस्ति। पाठस्य प्रारम्भे एकः संवादः प्रचलति। संवादमाध्यमेन वयं पाठविषये ज्ञास्यामः। अधुना वयं संवादं पश्यामः। कोणार्कदेवालयस्य प्राङ्गणम्। केचन बालकाः बालिकाश्च मन्त्रमुग्धाः देवालयं दृष्ट्वा परस्परं वार्तालापं कुर्वन्ति। अहो, भव्यः विशालः देवालयः। अये, किमयं देवालयः रथो वा? अयं तु कोणार्कः सूर्यस्य रथः। कोणार्कस्य कोऽर्थः? अर्कस्य अर्थात् सूर्यस्य कोणः। अस्याम् एव दिशि सूर्यः उदेति। गणयित्वा। अस्मिन् रथे तु 12 चक्राणि। पश्य पश्य, कथम् उत्कीर्णं वर्तते प्रत्येकं चक्रम्। चक्रस्य प्रत्येकम् अरमपि उत्कीर्णम्। मन्ये 12 चक्राणि एव 12 मासाः, 8 अराणि एव 8 प्रहराः। अहो, विज्ञानमयी एषा कल्पना। अस्माकं कालगणनायाः आधारस्य सूर्यस्य अद्भुता रचना। आकाशे ढक्काध्वनिः श्रूयते। सर्वे आश्चर्यचकिताः इतस्ततः पश्यन्ति। मन्दिरस्य प्राचीनेभ्यः पाषाणेभ्यः गभीरः ध्वनिः भवति। अहो, शृणुत, एते पाषाणाः किमपि वक्तुकामा एव। श्रूयतां श्रूयतां, कालोऽहम्। 11 पाठः कालोऽहम्। कालोऽहम्, अहं खलु कालः, विश्वस्य आत्माहम्। कलयामि गणयामि जगतः आयुः प्रमाणम्। सततं चक्रवत् परिवर्तमानः, भूतं वर्तमानं भविष्यदपि च वीक्षमाणः अहमेव साक्षी। जगतः उत्पत्तेः विकासस्य प्रलयस्य च। इदं जगत्तु पुनः पुनः जायते विलीयते च। परमहं सर्वदा विद्यमानोऽस्य सर्वं क्रियाकलापं पश्यामि। अहो, किं जानीथ यूयं? कियती प्राचीना इयं सृष्टिः? नैव, तर्हि शृणुत ध्यानेन। कृतयुगं त्रेतायुगं द्वापरयुगं कलियुगं चेति 4 युगानि। चतुर्णां युगानां समूहः एव महायुगम्। 71 महायुगानाम् एकं मन्वन्तरम्। 14 मन्वन्तराणां समूहः कल्पः। एकः कल्प एव ब्रह्मणः एकं दिनं मन्यते। ब्रह्मणः आयुः 100 वर्षाणि। अहो, श्रूयते शङ्खध्वनिः। युगादिपर्वणि कस्मिंश्चित् गृहे नूतनसंवत्सरस्य
अभिनन्दनसमारोह आयोज्यते। अद्य कलियुगं तु 52तमं शतकं प्रविशति। तदैव समारोहारम्भे कश्चन विद्वान् सङ्कल्पवाचनं करोति। विष्णोराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे प्रथमचरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले नन्दननाम संवत्सरे सूर्योत्तरायणे वसन्तर्तौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ गुरुवासरे उत्तराभाद्रपदनक्षत्रे शुक्लयोगे किंस्तुघ्नकरणे नामाहं मङ्गलकार्यं करिष्ये। अये कथम् इमं सङ्कल्पं श्रुत्वा विस्मिताः यूयम्। अयं तु वर्तमानकालदेशपरिचायकः। प्राचीनतमा हि एषा गणना। अपि ज्ञायते मदीयायाः अस्याः गणनाया आधारः। मम कलनस्य तु आधारः सूर्य एव। सूर्यस्य द्वे गति, उत्तरायणं दक्षिणायनं च। प्रत्येकम् अयनस्य अवधिः 6 मासाः। भारतीयमासानां नामानि नक्षत्रनामभिः सम्बद्धानि। पूर्णिमायां यत् नक्षत्रं भवति तेनैव नाम्ना तस्य मासस्य नाम भवति। यथा चैत्रे मासे पूर्णिमा चित्रानक्षत्रयुता भवति, अतः तस्य मासस्य नाम चैत्रः भवति। संवत्सरस्य तु विषये इदमुच्यते। षण्णाभेर्द्वादशाक्षस्य 24 पर्वणः यस्त्रिषष्टिशतारस्य वेदार्थं स परः कविः। षडरितव एव मे नाभयः। 12 मासा एव अक्षत्वेन गण्यन्ते। 24 पक्षा एव पर्वाणि। 6,300 दिनानि एव अराणि। परमहम् अखण्डः शाश्वतः विभुः च। नूतनसंवत्सरोत्सवदिवसे इदानीम् इयमेव मे शुभाशंसा। सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु। सर्वः कामानवाप्नोतु। सर्वः सर्वत्र नन्दतु। अधुना वयं प्रथमं वाक्यं पठामः। कालोऽहम्, अहं खलु कालः, विश्वस्य आत्माहम्, कलयामि गणयामि जगतः आयुः प्रमाणम्। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। कालः इत्यत्र काल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् समयः। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् कालः। खलु इति निश्चयार्थकम् अव्ययपदम् अस्ति, निश्चयेन इत्यर्थः। विश्वस्य इत्यत्र विश्व इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् संसारस्य। आत्मा इत्यत्र आत्मन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् आत्मा। कलयामि इत्यत्र कल् धातुः परस्मैपदं लट् लकारः उत्तमपुरुषः एकवचनं वर्तते, अर्थात् कलनाम् अथवा धारणं करोमि। गणयामि इत्यत्र गण धातुः परस्मैपदं लट् लकारः उत्तमपुरुषः एकवचनं वर्तते, अर्थात् गणनां करोमि। जगतः इत्यत्र जगत् इति तकारान्तनपुंसकलिङ्गशब्दः
षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् संसारस्य। आयुः प्रमाणम् इत्यत्र आयुः प्रमाण इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् आयुषः मापनम्। अधुना अवबोधनशैली माध्यमेन पाठस्य भावम् अवगच्छामः। अहं कालः अस्मि। अत्र अहम् इति पदं कस्मै प्रयुक्तम्? अत्र अहम् इति पदं कालाय प्रयुक्तम्। कः अस्ति? कालः अस्ति। किं कालः आत्मा अस्ति? आम्, कालः आत्मा अस्ति। कालः कस्य आत्मा अस्ति? कालः विश्वस्य आत्मा अस्ति। कलयामि अर्थात् कलनाम् अथवा धारणं करोमि। गणयामि अर्थात् गणनां करोमि। कः धारणं करोति? कालः धारणं करोति। किं कालः गणनाम् अपि करोति? आम्, कालः गणनाम् अपि करोति। कालः किं कलयति गणयति च? कालः आयुः प्रमाणं कलयति गणयति च। कालः कस्य आयुः प्रमाणं कलयति गणयति च? कालः संसारस्य आयुः प्रमाणं कलयति गणयति च। अधुना अग्रिमं वाक्यं पश्यामः। सततं चक्रवत् परिवर्तमानः भूतं वर्तमानं भविष्यदपि च वीक्षमाणः अहमेव साक्षी जगतः उत्पत्तेः विकासस्य प्रलयस्य च। अधुना वाक्यस्य पदपरिचयं शब्दार्थान् च पश्यामः। सततम् इति अव्ययपदं वर्तते, अर्थात् निरन्तरम्। चक्रवत् इति अव्ययपदं वर्तते, अर्थात् चक्रसदृशम्। परिवर्तमानः इत्यत्र परिवर्तमान इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् परिवर्तनशीलः। भूतम् इत्यत्र भूत इति अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् अतीतम्। वर्तमानम् इत्यत्र वर्तमान इति अकारान्त पुल्लिङ्गशब्दस्य द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् वर्तमानकालम्। भविष्यत् अर्थात् भविष्यम् इत्यत्र भविष्य इति अकारान्त पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् भविष्यकालम्। अपि इति अव्ययपदं वर्तते, अर्थात् पुनश्च। वीक्षमाणः इत्यस्मिन् पदे वीक्षमाण इति अकारान्त पुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् पश्यन्। साक्षी इत्यत्र साक्षिन् इति नकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् प्रत्यक्षदर्शी। जगतः इत्यत्र जगत् इति तकारान्त नपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् संसारस्य। उत्पत्तेः इत्यत्र उत्पत्ति इति इकारान्त स्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् उत्पन्नस्थितेः। विकासस्य इत्यत्र विकास इति अकारान्त पुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् प्रगतेः। प्रलयस्य इत्यत्र प्रलय इति अकारान्त पुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् विनाशस्य। अधुना अवबोधनशैली माध्यमेन पाठस्य भावावबोधनं कुर्मः। अहमेव इत्यत्र अहम् इति पदं कस्मै प्रयुक्तम्? अहमेव इत्यत्र अहम् इति पदं कालाय प्रयुक्तम्। कः निरन्तरं चक्रवत् परिवर्तनशीलः अस्ति?
कालः निरन्तरं चक्रवत् परिवर्तनशीलः अस्ति। निरन्तरं चक्रवत् परिवर्तनशीलः कालः किं किं पश्यति? निरन्तरं चक्रवत् परिवर्तनशीलः कालः संसारस्य भूतकालं वर्तमानस्वरूपम् एवं च भविष्यत्कालं पश्यति। कः साक्षी अस्ति? कालः साक्षी अस्ति। कालः कस्य साक्षी अस्ति? कालः उत्पत्तेः विकासस्य प्रलयस्य च साक्षी अस्ति। कालः कस्य उत्पत्तेः विकासस्य प्रलयस्य च साक्षी अस्ति? कालः संसारस्य उत्पत्तेः विकासस्य प्रलयस्य च साक्षी अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। इदं जगत्तु पुनः पुनः जायते विलीयते च, परमहं सर्वदा विद्यमानोऽस्य सर्वं क्रियाकलापं पश्यामि। अधुना वाक्यस्य पदपरिचयं शब्दार्थान् च पश्यामः। इदम् इत्यत्र इदम् इति मकारान्त नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् जगत्। जगत् इत्यत्र जगत् इति तकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् संसारः। तु इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। पुनः पुनः इति अव्ययपदे स्तः, अर्थात् वारं वारं। जायते इत्यत्र जन् धातोः आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उत्पद्यते। विलीयते इत्यत्र वि उपसर्गः ली धातुः आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् नष्टं भवति। परम् इति अव्ययपदं वर्तते, अर्थात् परन्तु। सर्वदा इति अव्ययपदं वर्तते, अर्थात् सदैव। विद्यमानः इत्यत्र विद्यमान इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् उपस्थितः। अस्य इत्यत्र इदम् इति मकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् संसारस्य। सर्वम् इत्यत्र सर्व इति अकारान्त सर्वनाम नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सम्पूर्णम्। क्रियाकलापम् इत्यत्र क्रियाकलाप इति अकारान्त पुल्लिङ्गशब्दस्य द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् गतिविधिम्। पश्यामि इत्यत्र दृश् धातोः परस्मैपदी लट्लकारः उत्तमपुरुषः एकवचनं वर्तते। अवलोकयामि इत्यर्थः। अधुना अवबोधनशैली माध्यमेन पाठस्य भावम् अवगच्छामः। किम् उत्पन्नं भवति? इदं जगत् उत्पन्नं भवति। किं विलीनं भवति? इदं जगत् विलीनं भवति। इदं जगत् कदा उत्पन्नं भवति, कदा च विलीनं भवति? इदं जगत् पुनः पुनः उत्पन्नं विलीनं च भवति। परन्तु कः सर्वदा विद्यमानः अस्ति? परन्तु कालः सर्वदा विद्यमानः अस्ति। जगतः उत्पत्तिं विलयं च कः पश्यति? जगतः उत्पत्तिं विलयं च कालः पश्यति। परं पश्यामि अर्थात् परन्तु अवलोकनं करोमि। कीदृशः कालः पश्यति? सर्वदा विद्यमानः कालः पश्यति। सर्वदा विद्यमानः कालः किं पश्यति? सर्वदा विद्यमानः कालः क्रियाकलापं पश्यति। सर्वदा विद्यमानः कालः कीदृशं क्रियाकलापं पश्यति? सर्वदा विद्यमानः कालः सर्वं क्रियाकलापं पश्यति। सर्वदा विद्यमानः कालः
कस्य सर्वं क्रियाकलापं पश्यति? सर्वदा विद्यमानः कालः अस्य जगतः सर्वं क्रियाकलापं पश्यति। अत्र वाक्ये सर्वदा विद्यमानोऽस्य सर्वं क्रियाकलापं पश्यामि अस्य इति पदं कस्य कृते प्रयुक्तम्? अत्र वाक्ये अस्य इति पदं जगतः कृते प्रयुक्तम् अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। अहो, किं जानीथ यूयं? कियती प्राचीना इयं सृष्टिः? नैव, तर्हि शृणुत ध्यानेन। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। अहो इति सम्बोधनात्मकम् अव्ययपदं वर्तते, अर्थात् अरे। जानीथ इत्यत्र ज्ञाधातोः लट् लकारः परस्मैपदं मध्यमपुरुषः बहुवचनम् अस्ति, अर्थात् अवगच्छथ। यूयम् इत्यत्र युष्मद् इति दकारान्त सर्वनामशब्दस्य प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् छात्राः। कियती इत्यत्र कियती इति ईकारान्त स्त्रीलिङ्ग सर्वनामशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। प्राचीना इत्यत्र प्राचीना इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् पुरातनी। इयम् इत्यत्र इदम् इति मकारान्त सर्वनाम्नः स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने इयम् इति रूपं भवति, अर्थात् एषा सृष्टिः। सृष्टिः इत्यत्र सृष्टि इति इकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् संसारः। न इति निषेधार्थकम् अव्ययपदं वर्तते। एव इति निश्चयार्थबोधकम् अव्ययपदं वर्तते, अर्थात् निश्चयेन। शृणुत इत्यत्र श्रु धातोः परस्मैपदं लोट् लकारः मध्यमपुरुषः बहुवचनम् अस्ति। श्रवणं कुरुत इत्यर्थः। ध्यानेन इत्यत्र ध्यान इति अकारान्त नपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् सावधानम्। अधुना अवबोधनशैली माध्यमेन पाठस्य भावम् अवगच्छामः। किं जानीथ इति कः पृच्छति? किं जानीथ इति कालः पृच्छति। कालः कान् पृच्छति? कालः छात्रान् पृच्छति। कालः किं पृच्छति? कालः किं भवन्तः जानन्ति यत् इयं सृष्टिः अतीव प्राचीना अस्ति इति पृच्छति। अत्र वाक्ये यूयम् इति पदं केषां कृते प्रयुक्तम्? अत्र वाक्ये यूयम् इति पदं छात्राणां कृते प्रयुक्तम्। इयम् इति सर्वनामपदं कस्मै प्रयुक्तम् अस्ति? इयम् इति सर्वनामपदं सृष्टेः कृते प्रयुक्तम् अस्ति। जानीथ इत्यस्य कर्तृपदं किम् अस्ति? जानीथ इत्यस्य कर्तृपदं यूयम् इति अस्ति। छात्राः किम् उत्तरं वदन्ति? छात्राः नैव, अर्थात् ते न जानन्ति इति उत्तरं वदन्ति। यदा छात्राः नैव इति उत्तरं वदन्ति तदा कालः किं वदति? यदा छात्राः नैव इति उत्तरं वदन्ति तदा कालः तर्हि शृणुत ध्यानेन इति वदति। अधुना अग्रिमं वाक्यं पश्यामः। कृतयुगं त्रेतायुगं द्वापरयुगं कलियुगं चेति 4 युगानि। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। कृतयुगम् इत्यत्र कृतयुग इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् शतयुगम्। त्रेतायुगम् इत्यत्र त्रेतायुग इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः
एकवचनं वर्तते, अर्थात् त्रेतायुगम्। द्वापरयुगम् इत्यत्र द्वापरयुग इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् द्वापरयुगम्। कलियुगम् इत्यत्र कलियुग इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् कलयुगम्। चत्वारि इत्यत्र चतुर् इति रेफान्तशब्दः विशेषणनपुंसकलिङ्गः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् चतुर्सङ्ख्यकानि। युगानि इत्यत्र युग इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् युगानि। अधुना अवबोधनशैलीमाध्यमेन पाठस्य भावबोधनं कुर्मः। सन्ति, कानि सन्ति? युगानि सन्ति। कति युगानि सन्ति? 4 युगानि सन्ति। कानि 4 युगानि सन्ति? कृतयुगं, त्रेतायुगं, द्वापरयुगं, कलियुगं च इति 4 युगानि सन्ति। अधुना अग्रिमं वाक्यं पश्यामः। चतुर्णां युगानां समूहः एव महायुगम्। 71 महायुगानाम् एकं मन्वन्तरम्। 14 मन्वन्तराणां समूहः कल्पः। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। चतुर्णाम् इत्यत्र चतुर् इति रेफान्तविशेषणनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं वर्तते, अर्थात् सत, त्रेत, द्वापर, कलि इति युगानाम्। युगानाम् इत्यत्र युग इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं वर्तते, अर्थात् चतुर्युगानाम्। समूहः इत्यत्र समूह इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् गणः। एव इति निश्चयार्थबोधकम् अव्ययपदं वर्तते। महायुगम् इत्यत्र महायुग इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् महायुगम्। 71 महायुगानाम् इत्यत्र 71 महायुग इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तेः बहुवचनं वर्तते, अर्थात् 71 महायुगानाम्। मन्वन्तरम् इत्यत्र मन्वन्तर इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् मन्वन्तरकालः। 14 मन्वन्तराणाम् इत्यत्र 14 मन्वन्तर इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् 14 मन्वन्तराणाम्। कल्पः इत्यत्र कल्प इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। अधुना अवबोधनशैलीमाध्यमेन वाक्यस्य भावावबोधनं कुर्मः। किं वर्तते? महायुगं वर्तते। कति युगानां समूहः महायुगम् इति भवति? चतुर्णां युगानां समूहः एव महायुगं भवति। कति महायुगानाम् एकं मन्वन्तरं भवति? 71 महायुगानाम् एकं मन्वन्तरं भवति। कति मन्वन्तराणाम् एकः कल्पः भवति? 14 मन्वन्तराणाम् एकः कल्पः भवति। अधुना अग्रिमं वाक्यं पश्यामः। एकः कल्प एव ब्रह्मणः एकं दिनं मन्यते। ब्रह्मणः आयुः 100 वर्षाणि। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। ब्रह्मणः इत्यत्र ब्रह्मन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् सृष्टिकर्तुः। दिनम् इत्यत्र दिन इति अकारान्तनपुंसकलिङ्गशब्दः
प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् दिवसः। मन्यते इत्यत्र मन् धातोः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अङ्गीक्रियते। आयुः इत्यत्र आयुस् इति सकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वयः। शतम् इत्यत्र शत इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् शतसङ्ख्यात्मकानि। वर्षाणि इत्यत्र वर्ष इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनं वर्तते, अर्थात् वर्षाणि। अधुना अवबोधनशैलीमाध्यमेन पाठस्य अवबोधनं कुर्मः। मन्यते। किं मन्यते? एकं दिनं मन्यते। कस्य एकं दिनं मन्यते? ब्रह्मणः एकं दिनं मन्यते। कति कल्पाः ब्रह्मणः एकं दिनं मन्यते? एकः कल्पः ब्रह्मणः एकं दिनं मन्यते। किम् एकः कल्पः एव ब्रह्मणः एकं दिनं मन्यते? आम्, एकः कल्पः एव ब्रह्मणः एकं दिनं मन्यते। अत्र वाक्ये शतम् इति पदं कस्य विशेषणम् अस्ति? अत्र वाक्ये शतम् इति पदं वर्षाणि इति पदस्य विशेषणम् अस्ति। शतं वर्षाणि कस्य वयः मन्यते? शतं वर्षाणि ब्रह्मणः वयः मन्यते। अधुना अग्रिमं वाक्यं पश्यामः। अहो, श्रूयते शङ्खध्वनिः। युगादिपर्वणि कस्मिंश्चित् गृहे नूतनसंवत्सरस्य अभिनन्दनसमारोहः आयोज्यते। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। श्रूयते इत्यत्र श्रू धातुः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् आकर्ण्यते। कस्मिंश्चित् इति अव्ययपदं वर्तते, अर्थात् कुत्रचित्। एतद् गृहे इति पदस्य विशेषणपदम् अस्ति। शङ्खध्वनिः इत्यत्र शङ्खध्वनि इति इकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् शङ्खनादः। युगादिपर्वणि इत्यत्र युगादिपर्व इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् नववर्षस्य समारोहे। नूतनसंवत्सरस्य इत्यत्र नूतनसंवत्सर इति अकारान्त नपुंसकलिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनं च वर्तते, अर्थात् नूतनवर्षस्य। अभिनन्दनसमारोहः इत्यत्र अभिनन्दनसमारोह इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् स्वागतसमारोहः। आयोज्यते इत्यत्र आङ् उपसर्गः युज् धातोः आत्मनेपदं लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् आयोजनं क्रियते। अधुना अवबोधनशैलीमाध्यमेन पाठस्य अवबोधनं कुर्मः। श्रूयते अर्थात् श्रवणं क्रियते। किं श्रूयते? शङ्खध्वनिः श्रूयते। कः आयोज्यते? अभिनन्दनसमारोहः आयोज्यते। कस्य अभिनन्दनसमारोहः आयोज्यते? नूतनसंवत्सरस्य अभिनन्दनसमारोहः आयोज्यते। नूतनसंवत्सरस्य अभिनन्दनसमारोहः कुत्र आयोज्यते? नूतनसंवत्सरस्य अभिनन्दनसमारोहः गृहे आयोज्यते। नूतनसंवत्सरस्य अभिनन्दनसमारोहः कस्मिन् गृहे आयोज्यते? नूतनसंवत्सरस्य अभिनन्दनसमारोहः कस्मिंश्चित् गृहे आयोज्यते।
कस्मिंश्चित् गृहे नूतनसंवत्सरस्य अभिनन्दनसमारोहः कदा आयोज्यते? कस्मिंश्चित् गृहे नूतनसंवत्सरस्य अभिनन्दनसमारोहः युगादिपर्वणि आयोज्यते। अधुना अग्रिमं वाक्यं पश्यामः। अद्य कलियुगं तु 52तमं शतकं प्रविशति। तदैव समारोहारम्भे कश्चन विद्वान् संकल्पवाचनं करोति। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। अद्य अत्र अद्यतनकालः इति अर्थे प्रयुक्तम् अव्ययपदम् अस्ति। कलियुगम् इत्यत्र कलियुग इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् कलियुगनामकयुगम्। 52तमम् इत्यत्र 52तम इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् 2+50तमम्। शतकम् इत्यत्र शतक इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् शतवर्षाणि कालपरिमाणम्। प्रविशति इत्यत्र प्र उपसर्गः विश् धातोः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् प्रवेशं करोति। समारोहारम्भे इत्यत्र समारोहारम्भ इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् समारोहस्य आरम्भे। संकल्पवाचनम् इत्यत्र संकल्पवाचन इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् धार्मिककार्यस्य प्रतिज्ञाकथनम्। करोति इत्यत्र कृञ् धातोः परस्मैपदं लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् विदधाति अथवा कार्यस्य करणम्। अधुना अवबोधनशैली माध्यमेन पाठस्य भावावबोधनं कुर्मः। प्रविशति अर्थात् प्रारम्भः अस्ति। किं प्रविशति? कलियुगं प्रविशति। कलियुगं कं प्रविशति? कलियुगं शतकं प्रविशति। कलियुगं कतमं शतकं प्रविशति? कलियुगं 52तमं शतकं प्रविशति। कलियुगं 52तमं शतकं कदा प्रविशति? कलियुगं 52तमं शतकम् अद्य प्रविशति। कः करोति? कश्चन विद्वान् करोति। कश्चन विद्वान् किं करोति? कश्चन विद्वान् संकल्पवाचनं करोति। कश्चन विद्वान् संकल्पवाचनं कदा करोति? कश्चन विद्वान् संकल्पवाचनं समारोहारम्भे करोति। अधुना अग्रिमं वाक्यं पश्यामः। विष्णोराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यम् अहम् अर्थात् विद्वान् करिष्ये। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। विष्णोराज्ञया इत्यत्र विष्णोः आज्ञया इति विच्छेदः अस्ति। विष्णोः इत्यत्र विष्णु इति उकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् विष्णुनामकस्य। आज्ञया इत्यत्र आज्ञा इति आकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तिः एकवचनं वर्तते, अर्थात् आदेशेन। प्रवर्तमानस्य इति पदे प्रवर्तमान इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् प्रचल्यमानस्य। ब्रह्मणः इत्यत्र ब्रह्मन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् सृष्टिकर्तुः। द्वितीयपरार्धे अस्मिन् पदे द्वितीयपरार्ध इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः
एकवचनं वर्तते। अर्थात् द्वितीयस्य उत्तरभागस्य अर्धभागे। श्वेतवाराहकल्पे इत्यत्र श्वेतवाराहकल्प इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् श्वेतवाराहनामके कल्पे। वैवस्वतमन्वन्तरे इत्यत्र वैवस्वतमन्वन्तर इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् वैवस्वतनामके मन्वन्तरे। अधुना अवबोधनशैलीमाध्यमेन पाठस्य अवबोधनं कुर्मः। करिष्ये अर्थात् करिष्यामि। कः करिष्यति? विद्वान् करिष्यति। विद्वान् किं करिष्यति? विद्वान् मङ्गलकार्यं करिष्यति। विद्वान् मङ्गलकार्यं कदा करिष्यति? विद्वान् मङ्गलकार्यं वैवस्वतमन्वन्तरे करिष्यति। विद्वान् वैवस्वतमन्वन्तरे मङ्गलकार्यं कदा करिष्यति? विद्वान् वैवस्वतमन्वन्तरे मङ्गलकार्यं श्वेतवाराहकल्पे करिष्यति। विद्वान् श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं कदा करिष्यति? विद्वान् श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं द्वितीयपरार्धे करिष्यति। विद्वान् कस्य द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं करिष्यति? विद्वान् ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं करिष्यति। विद्वान् कीदृशस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं करिष्यति? विद्वान् प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं करिष्यति। विद्वान् प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे मङ्गलकार्यं कस्य आज्ञया करिष्यति? विद्वान् प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे विष्णोः आज्ञया मङ्गलकार्यं करिष्यति। अधुना अग्रिमं वाक्यं पश्यामः। 28तमे कलियुगे प्रथमचरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले करिष्ये। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। 28तमे इत्यत्र 28तम इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् 28 एतत् कलियुगे इत्यस्य संख्यावाचकं विशेषणम् अस्ति। कलियुगे इत्यस्मिन् कलियुग इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् कलियुगनामके युगे। प्रथमचरणे इति पदे प्रथमचरण इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् प्रथमे चरणे। जम्बूद्वीपे अत्र जम्बूद्वीप इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् मेरुं परितः सप्तद्वीपेषु एकस्मिन् जम्बूनामके द्वीपे। भारतवर्षे इत्यत्र भारतवर्ष इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् भारतनामके देशे। भरतखण्डे अस्मिन् पदे भरतखण्ड इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् भारतस्य एकस्य भागस्य नामान्तरं तस्मिन्।
आर्यावर्तैकदेशे इत्यत्र आर्यावर्तैकदेश इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् आर्यावर्तनामके एकदेशे। यमुनातीरे इत्यत्र यमुनातीर इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् यमुनानद्याः तटे। दिल्लीमण्डले अस्मिन् पदे दिल्लीमण्डल इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् दिल्लीनामके मण्डले। अधुना अवबोधनशैली माध्यमेन पाठस्य भावम् अवगच्छामः। करिष्यति। कः करिष्यति? विद्वान् करिष्यति। विद्वान् किं करिष्यति? विद्वान् मङ्गलकार्यं करिष्यति। विद्वान् मङ्गलकार्यं कुत्र करिष्यति? विद्वान् मङ्गलकार्यं दिल्लीमण्डले करिष्यति। विद्वान् दिल्लीमण्डले मङ्गलकार्यं कुत्र करिष्यति? विद्वान् दिल्लीमण्डले यमुनातीरे मङ्गलकार्यं करिष्यति। विद्वान् यमुनातीरे दिल्लीमण्डले मङ्गलकार्यं कुत्र करिष्यति? विद्वान् यमुनातीरे दिल्लीमण्डले मङ्गलकार्यम् आर्यावर्तैकदेशे करिष्यति। विद्वान् आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले मङ्गलकार्यं कुत्र करिष्यति? विद्वान् आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले मङ्गलकार्यं भरतखण्डे करिष्यति। विद्वान् आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले मङ्गलकार्यं कदा करिष्यति? विद्वान् आर्यावर्तैकदेशे यमुनातीरे दिल्लीमण्डले मङ्गलकार्यं भरतखण्डे 28तमे कलियुगे प्रथमचरणे करिष्यति। अधुना अग्रिमं वाक्यं पश्यामः। नन्दननाम संवत्सरे सूर्योत्तरायणे वसन्तर्तौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ नामाहं मङ्गलकार्यं करिष्ये। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। नन्दननाम संवत्सरे इति पदे नन्दननाम संवत्सर इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् 6 संवत्सरेषु एकस्मिन् नन्दननामके संवत्सरे। सूर्यः इत्यत्र सूर्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। अर्थात् भानुः। उत्तरायणे इत्यत्र उत्तरायण इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् उत्तरायणभागे। वसन्तर्तौ इत्यत्र वसन्तऋतौ इति विच्छेदः अस्ति। अत्र वसन्तर्तु इति उकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् वसन्तकाले। चैत्रमासे इत्यस्मिन् पदे चैत्रमास इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् चैत्रनामके मासे। शुक्लपक्षे इति पदे शुक्लपक्ष इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् द्वयोः पक्षयोः एकस्मिन् शुक्लपक्षे। प्रतिपदायाम् इत्यस्मिन् पदे प्रतिपदा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् प्रथमायाम्। तिथौ इत्यत्र तिथि इति इकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते। अर्थात् दिनाङ्के अथवा दिवसे। अधुना अवबोधनशैली माध्यमेन पाठस्य अवबोधनं कुर्मः। मङ्गलकार्यं कः करिष्यति? मङ्गलकार्यं
विद्वान् करिष्यति। विद्वान् मङ्गलकार्यं कस्यां तिथौ करिष्यति? विद्वान् मङ्गलकार्यं प्रतिपदायां तिथौ करिष्यति। विद्वान् मङ्गलकार्यं प्रतिपदायां तिथौ कदा करिष्यति? विद्वान् मङ्गलकार्यं प्रतिपदायां तिथौ शुक्लपक्षे करिष्यति। विद्वान् शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं कस्मिन् मासे करिष्यति? विद्वान् शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं चैत्रमासे करिष्यति। विद्वान् कस्मिन् ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं करिष्यति? विद्वान् वसन्त ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं करिष्यति। विद्वान् वसन्त ऋतौ चैत्रमासे शुक्ले पक्षे प्रतिपदायां तिथौ मङ्गलकार्यं कदा करिष्यति? विद्वान् वसन्त ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं सूर्योत्तरायणे करिष्यति। विद्वान् वसन्त ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं सूर्योत्तरायणे कस्मिन् संवत्सरे करिष्यति? विद्वान् वसन्त ऋतौ चैत्रमासे शुक्लपक्षे प्रतिपदायां तिथौ मङ्गलकार्यं सूर्योत्तरायणे नन्दननाम संवत्सरे करिष्यति। अधुना अग्रिमं वाक्यं पश्यामः। गुरुवासरे उत्तराभाद्रपदनक्षत्रे शुक्लयोगे किंस्तुघ्नकरणे नामाहं मङ्गलकार्यं करिष्ये। अधुना वाक्यस्य पदपरिचयं शब्दार्थाञ्च पश्यामः। गुरुवासरे इत्यस्मिन् गुरुवासर इति अकारान्त पुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् वीरवासरे। उत्तराभाद्रपदनक्षत्रे इत्यत्र उत्तराभाद्रपदनक्षत्र इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् नक्षत्रेषु एकस्मिन् उत्तराभाद्रपदनामके नक्षत्रे इति। शुक्लयोगे इत्यत्र शुक्लयोग इति अकारान्त पुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् 28 योगेषु एकस्मिन् शुक्लनामके योगे इत्यर्थः। किंस्तुघ्नकरणे इत्यत्र किंस्तुघ्नकरण इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् 11 करणेषु एकस्मिन् किंस्तुघ्ननामके करणे इति। नामाहम् अत्र नामा अहम् इति विच्छेदः अस्ति, अर्थात् नामकः विद्वान् अथवा संकल्पवाचकः इति। मङ्गलकार्यम् इत्यत्र मङ्गलकार्य इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् शुभकार्यम्। करिष्ये इत्यस्मिन् पदे कृ धातुः उभयपदी लट् लकारः उत्तमपुरुषः एकवचनं वर्तते, अर्थात् करिष्यामि। अधुना अवबोधनशैली माध्यमेन पाठस्य अवबोधनं कुर्मः। करिष्ये अर्थात् करिष्यामि। कः करिष्यति? विद्वान् करिष्यति। विद्वान् किं करिष्यति? विद्वान् मङ्गलकार्यं करिष्यति। विद्वान् कदा मङ्गलकार्यं करिष्यति? विद्वान् किंस्तुघ्नकरणे मङ्गलकार्यं करिष्यति। विद्वान् कस्मिन् योगे किंस्तुघ्नकरणे मङ्गलकार्यं करिष्यति? विद्वान् शुक्लयोगे किंस्तुघ्नकरणे मङ्गलकार्यं करिष्यति। विद्वान् कस्मिन् नक्षत्रे शुक्लयोगे किंस्तुघ्नकरणे मङ्गलकार्यं करिष्यति? विद्वान् उत्तराभाद्रपदनक्षत्रे शुक्लयोगे किंस्तुघ्नकरणे मङ्गलकार्यं करिष्यति। विद्वान् कस्मिन् वासरे उत्तराभाद्रपदनक्षत्रे
शुक्लयोगे किं स्तुघ्नकरणे मङ्गलकार्यं करिष्यति? विद्वान् गुरुवासरे उत्तराभाद्रपदनक्षत्रे शुक्लयोगे किं स्तुघ्नकरणे मङ्गलकार्यं करिष्यति? अत्र वाक्ये नामाहम् इति पदं कस्य कृते प्रयुक्तम्? अत्र वाक्ये नामाहम् इति पदं विदुषः अर्थात् यः मङ्गलकार्यं करोति तस्य कृते प्रयुक्तम् अस्ति। एतावता अस्माभिः 11 कक्षायाः 11 पाठस्य प्रथमः भागः पठितः। अग्रिमे भागे पुनर्मिलामः। धन्यवादः।